శ్రీమాత్రే నమః. నఖానాముద్యోతైర్నవనళినరాగం విహసతాం कराणां ते कान्तिं कदय कदयामः कदमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसजनं समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदालोक्यासिङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्बे रमदनुजकुम्भः प्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तस्य बलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जहा समुत्तस्तौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्काळिन्दी तनुतरतरङ्गाकृति शिवे कृसे मध्ये किञ्चित् तव जननि यद्भाति सुधियां विमर्धादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योम प्रविशदिव नाभिं कुहरिणीम् स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिसनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकसनकैस्तृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधानद्धं देवि त्रिवळिलवलीवल्लिभिरिव